जातम्। आरब्धमस्ति इदानीम्। अवश्यम्। आरम्भं कुर्मः। भाषा स्वभावसरसा त्वमहं प्रसङ्गः, मन्दाकिनी मधुमयी त्वमहं तरङ्गः, मन्दारबालकलिका त्वमहं तदङ्गः, ज्योतिर्मयी विजयसे त्वमहं पतङ्गः। अयि संस्कृत संस्कृति समुपासकाः, यथा भवन्तः जानन्ति एव यदेशः संस्कृतसप्ताहः इदानीम् अस्माभिः अनुष्ठीयते। अद्य अस्य संस्कृतमहोत्सवसप्ताहस्य समापनक्रमः इदानीम् आचर्यते। तत्रापि समापनदिवसे अस्माभिः संस्कृतयुवसमवायः इति कश्चन कार्यक्रमः निश्चितः। एहि क्रीडामः इति द्वितीयदिवसे कार्यक्रमे अस्माभिः क्रीडाः प्रदर्शिताः। जनानां महान् तत्र प्रतिसादः दृश्यते। सर्वेपि प्रसन्नाः। संस्कृतेन एवं क्रीडाः भवितुमर्हन्ति वा? अद्य काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् इति यत् सुभाषितवचनमस्ति, तदनुगुणं वयं काव्यशास्त्रविनोदः कथं भवितुमर्हति इत्यपि सर्वेभ्यः दर्शयितुम् इच्छामः। सरलया संस्कृतभाषया एषः कार्यक्रमः अस्माभिः इदानीं प्रस्तुति क्रियते। अस्माकं मध्ये अस्य कार्यक्रमस्य मुख्य अतिथिरूपेण राष्ट्रीय स्वयंसेवक संघस्य जयपुर प्रान्तस्य प्रान्तप्रचारक महोदयः डॉक्टर शैलेन्द्र महोदयः अत्र उपस्थितः अस्ति। अस्माकं निवेदनेन सह झटिति एव संस्कृताय समयं कल्पितवान् इति वयं सर्वेपि प्रसन्नाः। तस्य उपस्थितिद्वारा अस्माकम् उत्साहः वर्धते। अस्माकं मातृसङ्घटनं राष्ट्रीय स्वयंसेवक संघः इदानीं पुनश्च महोदयः IIT रुड्की इत्यत्र अध्ययनं कृतवान्। सः एवं तकनीकी क्षेत्रे अपि अतीव निपुणः आसीत्। इदानीं राष्ट्रनिर्माणकार्ये सः संलग्नः अस्ति। तस्य वयं स्वागतं कुर्मः। अपि च संस्कृतभारत्याः क्षेत्रीयसङ्घटनमन्त्री श्री हुलासचन्द्र महोदयः अपि अत्र अस्माकं मार्गदर्शनाय उपस्थितः। पूर्वं वयं क्रीडाप्रस्तुतिम् अत्र पश्यामः। अनन्तरं वयं अस्माकम् अतिथिचरणानां पाथेयं यद् वचनमस्ति तद् वयं श्रोष्यामः। इदानीं येषां कार्यक्रमस्य प्रस्तुतिः यदा भवति यस्य गणस्य, तदा तस्य गणस्य एव जनाः वीडियो आन् कृत्वा स्थापयन्ति। अन्ये जनाः वीडियो आफ् कृत्वा स्थापयन्ति चेत् तेषामेव चित्रं फेस्बुक् इत्यत्र आमुखपटले लैव् भवति। इदानीं किं श्री हुल्लास् महोदयः मम वचनानि शृणोति वा? चन्द्रशेखर महोदयस्य तु आं शृणोमि। सर्वेभ्यो नमो नमः। नमो नमः अतिथिभ्यः। डॉक्टर शैलेन्द्र महोदयः अपि श्रोतुं शक्नुवन्ति। तेषां मुखेन ज्ञायते मया। अस्तु अस्तु। इदानीं अन्तरिक्ष अग्रवालः सरस्वती वन्दनां करिष्यति। ततः पूर्वम् अहं ध्येयमन्त्रं पठामि। अहं पठामि, भवन्तः केवलं शृण्वन्तु सर्वेपि। भवतामपि मुखकमलं दर्शयन्तु। ओहो, मम एतदा वीडियो सम्यक् नास्ति, भवतामेव मुखं दृश्येत। मम वचनानि एव शब्दप्रमाणकः। वयं महाभाष्ये पतञ्जलि कथयति यत् शब्द आह तदस्माकं प्रमाणं। तर्हि तदेव प्रमाणम् अस्ति। अस्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य
प्रचाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। श्री अंतरिक्ष अग्रवालः निनादय नवीनामये वाणी वीणा। आम नमो नमः गुरु। सरस्वती वंदना इदानीं मया प्रस्तूयते। निनादय नवीनाम् अये वाणी वीणाम् मृदुं गाय गीतिं ललितनीतिलीनाम्। निनादय नवीनाम् अये वाणी वीणाम् मृदुं गाय गीतिं ललितनीतिलीनाम्। मधुरमञ्जरी पिञ्जरी भूतमाला वसन्ते लसन्तीह सरसारसालाः। मधुरमञ्जरी पिञ्जरी भूतमाला वसन्ते लसन्तीह सरसारसालाः। कलापाः ललितकोकिलाकाकरीणां निनादय नवीनामये वाणी वीणाम्। वहति मन्दमन्दं सनीरे समीरे कलिन्दात्मजायाः सवानीरतीरे। वहति मन्दमन्दं सनीरे समीरे कलिन्दात्मजायाः सवानीरतीरे। नतां पङ्क्तिमालोक्य मधुमाधवीनां नतां पङ्क्तिमालोक्य मधुमाधवीनां निनादय नवीनामये वाणी वीणाम्। ललितपल्लवे पादपे पुष्पपुञ्जे मलयमारुतोच्चुम्बिते मञ्जुकुञ्जे। ललितपल्लवे पादपे पुष्पपुञ्जे मलयमारुतोच्चुम्बिते मञ्जुकुञ्जे। स्वनन्तीं ततिं प्रेक्ष्य मलिनामनीनां निनादय नवीनाम् अये वाणी वीणाम्। लतानां नितान्तं सुमं शान्तिशीलं चलेदुच्छलेत् कान्तसलिलं सलीलम्। लतानां नितान्तं सुमं शान्तिशीलं चलेदुच्छलेत् कान्तसलिलं सलीलम्। तवाकर्ण्यवीणामदीनां नदीनाम् तवाकर्ण्यवीणामदीनां नदीनां निनादय नवीनाम् अये वाणी वीणाम्। मृदुं गाय गीतिं ललितनैतिलीनाम् निनादय नवीनामये वाणी वीणाम्। निनादय नवीनाम् अये वाणी वीणाम्। साधु सुंदरी प्रस्तुति। आचार्यस्य जानकीवल्लभशास्त्रिणः इयम् अतीव सुंदरी रचना अस्माभिः कर्णाभ्यां पीता। इतः परं गीतानि शृण्वन्ति वा इति गीताधारित काचित् क्रीडा भविष्यति। तदर्थं श्री अभिषेक महोदयः सदस्याश्च निवेद्यन्ते। कृपया स्वक्रीडायाः आरम्भं कुर्वन्तु। आचार्य मम यन्त्रमिदानीं सम्यक् न चलति, अतः अहं तत् प्रतिनिवेदयामि यत् प्रहेलिकाभिः पदार्थानुमानम् इति क्रीडा प्रथमा भवेत्, यतोहि किञ्चित् यन्त्रं वैपरीत्यं भजते मम। ओहो, अस्तु, तर्हि प्रहेलिकया आरम्भं कुर्मः। अवश्यम्।
तर्हि हम्म। कोऽहं वदतु साम्प्रतम् मन्थनगाला विपाशा जैन द्वाभ्याम् एषा क्रीडा चलिष्यति। सर्वेभ्यो नमः। सर्वेभ्यो सर्वेभ्यो श्रोत्रेभ्यः तथा च अत्र आगतेभ्यः सर्वेभ्यः अपि युवविद्वद्भ्यः नमः। अधुना एका क्रीडा आवाभ्याम् अत्र आरभ्यते। सा क्रीडा वर्तते प्रहेलिकाभिः ज्ञानं, वस्तुज्ञानम्, अर्थज्ञानं। तर्हि अत्र आवाभ्याम् एका प्रहेलिका दास्यते। तत्र नियमाः विपाशा वदति कथं एकेका प्रहेलिका दास्यते। तत्र यमपि उत्तरं भवन्तः मनसि चिन्तयन्ति एकवारं योऽपि यदपि भवन्तः मनसि चिन्तयन्ति एकैकवारं वदन्तु। अनन्तरं चिन्तनं कृत्वा स्वकीयं निश्चयम् अत्र स्थापयन्तु। अन्ते यः सर्वाधिकाः प्रहेलिकाः जानाति सः एव अत्र विजेतृत्वेन उद्घोष्यते। तथा च लाइव चैट मध्ये अत्र ये जनाः फेसबुक पटले अपि अस्मान् पश्यन्ति तेषां कृते अपि अत्र प्रश्नाः भविष्यन्ति। अतः भवन्तः अपि भवत्सु अपि यः कश्चित् अपि सर्वप्रथमं सम्यक् उत्तरं ददाति तस्य नाम इतः अस्माभिः उद्घोष्यते। तर्हि अन्यान् नियमान् वक्तुम् अहं विपाशां निवेदयामि। विपाशा। सर्वेभ्यः नमो नमः। अद्यतनीया या क्रीडा वर्तते तस्याः नाम अस्ति कोऽहं वदतु साम्प्रतम्। भवतां स्क्रीन् उपरि एका प्रहेलिका प्रदर्शयिष्यते। तस्याः प्रहेलिकायाः कुत्रचित् एका समस्या अस्ति, सा समस्या पूर्णीया भविष्यति। कुत्रचित् च प्रहेलिका एव अस्ति, तया प्रहेलिकया कः पदार्थः सूच्यते तत् सर्वैः वक्तव्यं भविष्यति। पुनः वयं तत्र वयं सर्वान् पृच्छामः यत् एतस्याः प्रहेलिकायाः उत्तरं केवलम् उत्तरम् एव वक्तव्यं। कथम् एतत् उत्तरम् अस्ति, अस्याः प्रहेलिकायाः कः अर्थः अस्ति, तत् सर्वं वक्तव्यं न भविष्यति। सर्वैः यदा उत्तरं दास्यते तदनन्तरम् एव वयं यदा उत्तरं यत् समीचीनम् उत्तरम् अस्ति तद् वक्ष्यामः, तदेव वयमेव वक्ष्यामः यत् कथम् एतस्याः प्रहेलिकायाः एतत् उत्तरं वर्तते। पुनश्च यथा मन्थनेन उक्तम् अस्ति यत् वयं फेसबुक मध्येपि ये जनाः सन्ति तेपि तत्र कमेंट्स मध्ये उत्तरं लिखतु, यतः वयं तत्र अपि पश्यामः यत् केन उत्तरं दत्तम् अस्ति तेषाम् अपि नामोल्लेखनं वयम् अत्र करिष्यामः। अतः एषा क्रीडा या अस्ति सा क्रीडा सर्वेषाम् एव कृते अस्ति। अतः सर्वे ध्यानेन एव शृण्वन्तु। पुनश्च प्रहेलिकानां, यतः प्रहेलिका अपि काव्यस्य एकम् अङ्गं वर्तते, ताः प्रहेलिकाः आस्वादयन्तु च। धन्यवादः। मन्थनः आयोजकौ इदानीं निवेद्यते। उभौ आयोजकौ किञ्चित् निवेद्यते। अल्पीयान् कालः अस्मभ्यं, यतोहि अस्माकं विलम्बेन कार्यक्रमः अयं प्रारब्धः, अतः भवन्तौ उभौ अपि प्रार्थ्येते यत् अविलम्बेन अस्य कार्यक्रमस्य आचरणं भवन्तौ कुरुताम्। अहं सर्वान् अपि अधुना ये कोहोस्ट रूपेण सज्जिताः सन्ति तान् निवेदयामि, यमपि न जानन्ति तान् अत्र प्रवेशं मा ददातु। राजाराम महोदयः, भवतः अधुना कक्षा नास्ति, सो मदीय कक्षायाः विद्यार्थी अस्ति, तर्हि अधुना भवान् गच्छतु। अधुना नमामि। अस्तु, तर्हि अचिरम् एव प्रारम्भं कुर्मः। विपाशा महोदया, भवती दर्शयति वा? भवान् एव करोतु, शीघ्रं भविष्यति। यतोहि तत्र मम यन्त्रे तत्र वाट्सएप न उद्घाट्यते। अस्तु, उद्घाटितम् अस्ति खलु? आमाम्, अहं करोमि तदा। अस्तु, अहं प्रथमां प्रहेलिकां शेर् करोमि। किञ्चित् तिष्ठतु।
एकनिमेषम्। उद्घाटितम्। अत्र मया च विभाषया च एकैका पङ्क्तिः वक्ष्यते। प्रथमायां प्रहेलिकायां तत्र अन्तिमा पङ्क्तिः अवशिष्यते। तर्हि सा अन्तिमा पङ्क्तिः का भवितुम् अर्हति इति भवन्तः चिन्तयन्तु। कस्तूरी जायते कस्मात् को हन्ति करिणां कुलं किं कुर्यात् कातरो युद्धे। अन्तिमे तत्र का पङ्क्तिः आयाति इति भवन्तः योजयन्तु। अनुष्टुप् छन्दः वर्तते, अतः तस्मिन् एव छन्दसि उत्तरं ददतु। अहं जानामि, अहं जानामि। भवन्तः तु संयोजकाः। पूर्वम् अन्येभ्यः सर्वेभ्यः अहम् उत्तरं ददामि। किं चिन्तयन्ति नाम अत्र किं भवितुम् अर्हति, किं भवितुम् अर्हति इति भवन्तः चिन्तयन्ति। अहं चिन्तयन्तु सर्वे। भावेशवर्यः। मृगात् सिंहो पलायते। मृगात् सिंहो पलायते चिन्तनीयं खलु। तथापि दीपज्योति न जाने, पलायते इति अन्तिमं स्यात्। यतोहि कथं नहीं व्यर्थमेव दृश्यते। अन्यः कश्चित् अश्विनी महोदयः, अश्विनी महोदया, शिवानी महोदया, अस्तु। अस्माकं श्रोतृषु अपि ये जनाः यदि उत्तरं जानन्ति चेत् तत्र लिखन्तु। तत्र प्रायः अर्धनिमेषात्मकः विलम्बः भवति यतः। तस्मादेव समयः अत्र दास्यते। अस्तु, यदि पूर्वमेव पठितमस्ति चेत् तर्हि भवन्तः उत्तराणि दातुं शक्नुवन्ति। अत्र या अन्तिमा पङ्क्तिः अस्ति तस्यां पङ्क्त्यां तत्र प्रत्येकं पदं प्रत्येकस्य पदस्य प्रथमस्य पदस्य प्रथमः वर्तते उत्तरं। तर्हि एकवारं पुनः चिन्तयन्तु। अस्तु, भावेश आचार्यः फेसबुक मध्येपि कानिचन उत्तराणि आगतानि। यथा विघ्नेश महोदयस्य तत्र उत्तरं वर्तते मृगात् सिंहः पलायते। पुनश्च जनार्दन महोदयस्य अपि वर्तते मृगात् सिंहः पलायनम् इति। पलायनम् इति सम्यक् उत्तरम्। यदि अधिकाधिकजनाः तत्र उत्तरं वदन्ति, अतः मम एव तत्र काचित् त्रुटिः अस्ति, अतः एतत् उत्तरं सम्यक् एव स्यात् इति मन्ये। कस्तूरी जायते कस्मात्, कस्तूरी मृगात् जायते, को हन्ति करिणां कुलं सिंहः, किं कुर्यात् कातरो युद्धे, पलायनं मृगात् सिंहः पलायते। एवं तथापि पलायनं कुर्यात्, तथापि अत्र वाक्यं स्यात्, अतः पलायते इत्येव सम्यक्। अतः भावेश आचार्याणाम् उत्तरं वयं तत्र स्वीकुर्मः। ते 10 अङ्कान् प्राप्नुवन्ति। करतलध्वनिना स्वागतं कुर्मः। विपाशां निवेदयामि, द्वितीयां प्रहेलिकां पृच्छतु। भवती पृच्छतु। तत्र अस्तु, द्वितीया प्रहेलिका वर्तते सीमन्तिनी शुका शान्ता राजा को भूत गुणोत्तमः विद्वद्भिः का सदा वन्द्या अत्रैवोक्तं न बुध्यते। त्रयाणां प्रश्नानाम् उत्तरं सीता रामः विद्या। कृपया सीता रामः विद्या।
कृपया उत्सुकाः मा भवन्तु, अहं पृच्छामि एकैकं कृत्वा। कृपया क्षम्यताम्, एकवारं पुनः प्रहेलिकां पठामि, पुनश्च अहं पृच्छामि, क्षम्यताम्। सीमन्तिनी शुका शान्ता, राजा को भूत गुणोत्तमः, विद्वद्भिः का सदा वन्द्या, अत्रैवोक्तं न बुध्यते। दीपज्योति महोदयः उत्तरं ददाति, कृपया वदतु। सीता रामः विद्या। सीता रामः विद्या इति महोदयेन उक्तं, तत् समीचीनं वा न वा इति वयं पश्यामः। पुनः अन्ये ये केपि इच्छन्ति ते कृपया हस्तम् उत्तोलयन्तु। ये केपि उत्तरं अन्ये ये केपि इच्छन्ति उत्तरं दातुं ते कृपया हस्तम् उत्तोलयन्तु। पुनश्च वयं चैट् मध्ये अपि पश्यामः यत् कः उत्तरः वर्तते। पुनः आगतः धर्मपाल महोदयस्य, अस्माकं ये अग्रजाः सन्ति तेषाम् उत्तरम् आगतं यत् सीतारामः विद्या इति। पुनश्च जनार्दन महोदयेन पुनः उत्तरं दत्तमस्ति यत् सीतारामः विद्या। गोविन्द महोदय तिष्ठतु, कश्चित् वक्तुं शक्नोति वा कथं तद् भवितुम् अर्हति, एतत् चिन्तयन्तु। तदपि अत्रैव उक्तं, परन्तु अस्माभिः तु न दृश्यते। दीपज्योति महोदयः एव वदति, यतः अन्ये न समर्थाः तत्र फेस्बुक् मध्ये वक्तुं। सर्वत्र नाम यद् आद्याक्षरं वर्तते प्रतिपादम् आद्याक्षरम् अन्त्याक्षरं च मेलयित्वा सीता रामः विद्या इत्येवम् उत्तरं प्राप्यते। बहु समीचीनं। यत् प्रथमस्य पङ्क्ते प्रथमायाः पङ्क्तेः आद्याक्षरम् अन्त्याक्षरं, पुनश्च एवमेव द्वितीयायाः पङ्क्तेः अपि तृतीयायाः पङ्क्तेः अपि, एवं कृत्वा त्रयाणां प्रश्नानाम् उत्तरं सम्भवति यत् सीता रामः विद्या इति। बहु सम्यक्। तृतीयः प्रहेलिका अस्ति। ओ, पंचमी उद्घाटिता, चिंता नास्ति इत्येव पठामः। अचिरम् उत्तराणि मा ददतु, अचिरम् उत्तराणि मा ददतु। एकवारम् अस्माकं श्रोतृभ्यः अपि अवसरं ददतु, यतः तत्र फेस्बुक् मध्ये 30 क्षणानन्तरम् आगच्छति, अतः तेषां कृते विलम्बेन श्रूयते। अतः किञ्चित् यदि अवसरः दीयते तेपि तत्र उत्तरं दास्यन्ति। त्रिनेत्रो अपि शिवो नास्मि, घटो नास्मि जलान्वितः, कूर्चश्मश्रु युतो नित्यं, नरो नास्मि ब्रवीतु माम्। अति सरलम्। किम् संस्कृत भाषा अपि एवमेव अतीव सरला एव वर्तते। तादृशी इयं प्रहेलिका। आम्, उत्तरम् अहं वदामि। उत्तरं मया तत्रैव दत्तं। पूर्वमेव यः नारिकेलफलम्। गोविन्द महोदयेन उत्तरितः प्रश्नः। आम्, सर्वे एव कृपया आम् पुनः सारयतु, अन्ये अपि वदेयुः इति। अश्विनी महोदय वक्तुं शक्नोति वा कथं नारिकेलफलम् इति, कथं प्रतिपाद्यताम्? त्रिनेत्रः, नारिकेलफलस्य उपरि तनभागे तत्र नेत्रत्रयम् अस्ति, अतः पुनः घटो नास्मि जलान्वितः, नारिकेलफलं जलयुक्तमपि अस्ति, कूर्चश्मश्रुयुक्तो युतो नित्यं, श्मश्रुः अपि तस्य भवति, अतः नारिकेलफलमिति उत्तरं भवति। श्रुः तु न भवति, तथापि श्मश्रुः एव प्रतीयते। कृपया एकवारम् अहं वदामि यत् फेस्बुक् मध्ये केन उत्तरितं। विघ्नेश महोदयेन, पुनश्च रूपेन्द्र सिंह चौहान महोदयः अपि अस्माकं सकाशात् सन्ति, तेन इति उत्तरितं। पुनश्च जनार्दन महोदयेन, तेषामपि अहं साधुवादं विदधामि। विघ्नेशेन इत्यपि उक्तं यत् अभिषेक वचः द्वित्वतां प्राप्नोति। इदानीं तत्र इको आगच्छति। अस्तु, अनचि च इति सूत्रमेव नास्ति, कथं द्वित्वं प्राप्नोति मम वचः। वस्तुतः अभिषेक भवान् उभाभ्यां यन्त्राभ्यां तत्र अस्ति, एकं म्यूट् करोतु, तेन सम्यक् भवेत्।
तदेव आम् अधुना सम्यक् आगच्छति अग्रे चलामः यतोहि अनेकाः प्रहेलिकाः सन्ति विपाशां निवेदयामि अग्रे पृच्छामि अपरा प्रहेलिकाम् एकैकां उद्घाटयामि पङ्क्तिं वदावः एकैकां पङ्क्तिं यानस्याङ्गं हरेः शस्त्रं चिह्नं भारत भूपतेः चलन्तं वर्तुलाकारं यो जानाति स पंडितः पुनः पंडिताः तिष्ठन्तु यः जानाति सः पंडितः तिष्ठतु पुनः उच्यते वा एकवारं यानस्याङ्गं हरेः शस्त्रं चिह्नं भारत भूपतेः चलन्तं वर्तुलाकारं यो जानाति स पंडितः सर्वेषाम् उत्तराणि चक्रम् एव चक्रं तदेव कृपया चक्रम् तिष्ठतु इत्यस्य किञ्चित् येन तत्र फेस्बुक् मध्येपि उत्तरम् आगच्छेत् इति दीपज्योति महोदयं निवेदयामि कृपया अत्र एव उत्तराणि ददतु तत्र यतोहि भवन्तः जानन्ति पूर्वमेव दीपज्योति महोदयेन तत्र सर्वव्यापिता दृश्यते तत् दर्शयते सर्वत्र एव सर्वव्यापी श्रोतॄणां कृते भारतभूमेः चिह्नं चक्रमस्ति चलन्तं वर्तते तथा वर्तुल इति सर्क्युलर् वर्तुलाकारं वर्तते तथा यानस्य अङ्गमपि अस्ति शस्त्ररूपेण अपि तत् चक्रं प्रयुज्यते यतोहि तद् यदा कस्यचित् अपि शस्त्रस्य प्रयोगः न भवितुमर्हति तदा अन्ते एतत् चक्रं प्रयुज्यते अतः नारायणस्य शस्त्रमिति सुदर्शनचक्रमिति तत्र सम्यक् सर्वैरेव उत्तरितम् अत्र अतीव सरला इयं प्रहेलिका अतः नामानि अहं न वदामि एकैकस्य सर्वैः एव दत्तं पुनश्च फेस्बुक् मध्ये वेदांश दीक्षित महोदयः वर्तते तेनापि सर्वे पंडिताः आम् सर्वे एव पंडितः पश्यामि आम् अग्रे अहं सारयामि वा आमाम् अग्रे सारयन्तु वेदांश दीक्षितः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य शास्त्री द्वितीयवर्षस्य निपुणः छात्रः वर्तते क्रमेण प्रहेलिकाः न आगच्छन्ति परन्तु तथापि भवान् किञ्चित् भवन्तः सहन्तां तत्र पृच्छन्तु अभिभाषा महोदय एषा प्रहेलिका वर्तते न तस्यादिः न तस्यान्तः मध्ये यः तस्य तिष्ठति तवाप्यस्ति ममाप्यस्ति यदि जानासि तद्वद कृपया किञ्चित् तत्र नियन्त्रणं भवेत् उत्तरदाने किञ्चित् नियन्त्रणं भवेत् येन अन्येपि तत्र चिन्तयितुं शक्नु बहवः सन्ति अत्र चैट् मध्ये ये दातुम् इच्छन्ति अहं पृच्छामि किञ्चित् कालं तत्र तिष्ठतु येन अन्येपि तत्र अन्येषामपि चिन्तनं भवेत् ये न जानन्ति शिवानी महोदय किमपि प्रतीयते वा को अर्थः प्रतीयते न तस्य आदिः न तस्य अन्तः मध्ये एकेन उक्तं कञ्चुकम् कञ्चुकं तवाप्यस्ति ममाप्यस्ति कञ्चुकम् इति आकाशं प्रायः स्यात् आकाशं व्याप्यद्रव्यं नेत्रं वा नेत्रं कथं भविष्यति महोदय अश्विनी महोदय कृपया आदिरपि नास्ति तस्य अन्तोऽपि नास्ति सः मध्ये तिष्ठति तत्तत् मध्ये तिष्ठति आकाशः सर्वेषां भवति अन्तरिक्षमहोदय वदति अहं वदामि आकाशम् इति आकाशं कथम् अभिषेकमहोदयः कृपया अभिषेकमहोदय कृपया बोधयतु आकाशपदार्थः व्याप्य पदार्थः अस्ति व्यापकः पदार्थः अस्ति न तु व्याप्यः व्यापकपदार्थः अस्ति तच्चैकं विभुनित्यं च इति आकाशलक्षणे न्यायशास्त्रे सुदृश्यते अतः आकाशः अत्रापि अस्ति मध्ये सा तिष्ठति कथं तर्हि तस्य तु स्थितिः सर्वत्र स्यात् खलु फेस्बुक् मध्ये
शृणोतु शृणोतु फेसबुक मध्ये टिप्पणी आगता अभिषेकः नैयायिकवत् चिन्तयति इति कः तथा वदति? समीचीनं नास्ति तत्र भावेश महोदयेन समीचीनम् उत्तरं प्रदत्तं नयनम् इति भावेश महोदयः एव बोधयेत् यत् कथं नयनम् इति उत्तरं भविष्यति अनम्यूट इति करोतु अमौनी करोतु आत्मानं न तस्यां मध्ये तिष्ठति श्रूयते अधुना श्रूयते श्रूयते किञ्चित् आम् अस्तु अस्तु इदानीं मति प्रचलति न आदिः न अन्तः मध्ये केवल लिखितमस्ति न यदा रवः न आयाति रवः न आयाति नयन किं नयन अस्तु इदानीम् अग्रे सरामः नेत्रयोः भेदः वा अत्र न इति अक्षराणि अपेक्षितानि यतोहि न आदिः अतः न अन्तः न मध्ये य न य नः इति शब्द तत्र आम् अतः समीचीनम् उत्तरं कृपया आम् इदं प्रत्यक्ष प्रमाणस्य उत्तरमस्ति अहम् अनन्तरं वयं चर्चां कुर्मः अनन्तरं वयं अस्तु अन्तिमां बहु समयः अस्ति आम् एकवारम् अहं वदामि यत् यतः एतस्यै प्रहेलिकायै बहूनि उत्तराणि आगतानि तेषां नामानि वदामि विघ्नेश महोदयस्य सम्यक् उत्तरं वर्तते मयंक पाण्डेय महोदयस्य पुनश्च घनश्याम हर्देनिया महोदयस्य प्रिंस जैन इति अस्माकं फेसबुक चैट् मध्ये अस्ति तेषामपि उत्तरं सम्यक् उत्तरितम् आम् अतः अस्तु सम्यक् आम् प्रहेलिकां कृपया गुरुजी बोधयतु यदा समयः भविष्यति अभवत् अन्तिमः एव समयः समाप्तः इदानीम् अन्यां क्रीडां कुर्वन्तु कृपया अस्तु अस्तु तदा धन्यवादः सर्वेभ्यः मन्थना वदतु आमामां तदेव भवतु नाम अन्याः प्रहेलिकाः अत्र भवन्तः सर्वेपि प्रहेलिका क्रीडका ये सन्ति तेभ्यः एकां समस्यां ददामि यदा जानन्ति तदा भवन्तः मां सूचयन्तु इदानीमेव वक्तव्यमिति नास्ति मक्षिका पादघातेन कम्पितं भुवनत्रयम् मक्षिका पादघातेन कम्पितं भुवनत्रयम् ये केचन शृण्वन्ति ये केपि उत्तरं जानन्ति ते अस्माकं कृते अथवा अत्र फेसबुक इत्यत्रापि टिप्पणी मध्ये स्थापयितुं शक्नुवन्ति मक्षिका पादघातेन कम्पितं भुवनत्रयम् भवत्सु अपि यदि कश्चित् पण्डितः अस्ति तर्हि विचार्य अनन्तरं मां वक्तुं शक्नुवन्ति इदानीमेव वदन्तु इति नास्ति अस्ति वा महोदय पदार्थः अस्ति कोऽपि भवान् समस्यापूर्तिः करणीया अस्ति अस्तु अस्तु एवं वा मया प्रेषितम् अस्ति सर्वे एव पश्येयुः अभिषेक महोदयः निवेद्यते नमो नमः सर्वेभ्यः सर्वेभ्यः प्रेक्षकेभ्यः अपि च सर्वेभ्यः उत्तरदातृभ्यः नमांसि वितनोमि ततश्च क्रीडामिमां प्रारभे वस्तुतः अस्याः क्रीडायाः आयोजकः मम मित्रं विघ्नेशः अस्ति परं तस्य कण्ठे काचित् पीडा अस्ति एतत् कारणात् इमां क्रीडाम् आयोजयितुम् अहम् अत्र सन्नद्धः अस्मि अस्याः क्रीडायाः नाम भवतां पटले दृश्यते इदानीं गीतानि शृण्वन्ति किं श्रूयते सर्वैः अस्तु अत्र किमस्ति हिंदी चलचित्राणां भावानुवादः अस्माभिः विहितः वर्तते तं भावानुवादं दृष्ट्वा किम् इदं मूलं हिंदी गीतम् अस्ति इति भवद्भिः अनुमातव्यमस्ति यः सम्यक् उत्तरयिष्यति सम्यक् अनुमानं करिष्यति सः साधुवादम् अवश्यं प्राप्स्यति मया इतः उत्तरदातॄणां नामानि उच्चारयिष्यन्ते अतः कृपया यमहम् आदिशामि प्रश्नं अनुमातुं स एव कृपया उत्तरं दद्यात् नान्यः अस्तु क्रीडामिमां वयम् आरभामः पश्यन्तु त्वं दिनमिव अहं रात्रिरिव एहि सन्ध्येव आवां मिलेवः मंथनः मंथन महोदयः
भवान् हिन्दी गीतमस्ति, हिन्दी गीतमस्ति। अहं वदामि। त्वं दिनम् इव तु हि है। अहं वदामि। न न क्रमेण क्रमेण सारयतु। अहमपि जानामि यतः। पुरातनं गीतम् उत नूतनं? नूतनमस्ति। एवं वा? तू ही है दिन मेरा तू ही है रात। आओ शाम को मिलते हैं। पार्टी अस्तु, इदानीम् अन्येभ्यः अवसरः दीयते मया। कः इदानीं वक्तुम् इच्छति? दीपज्योति। अस्तु, शिवानी महोदया, शिवानी महोदया वदति। मोह मोह के धागे। अवश्यम् अवश्यं, गीतपङ्क्तिं कृपया वदतु महोदया। अस्तु, मूलगीतम् अनुमितं शिवानी महोदयया। ये मोह मोह के धागे इति किञ्चित् हिंदी चलचित्रगीतमस्ति। तस्य चलचित्रस्य नाम वर्तते दम लगा के हैसा इति। ततः गीतात् तदेव शिवानी दीदी गायति। अभिषेकः शिवानी दीदी गायति। समंसं गायतु, गायतु कृपया। संस्कृतेनैव गातुं शक्नोति? न हिन्द्यां गायतु। तू दिन मेरा मैं रात दोनों आ मिलके क्या मिल जाए सायों की तरह ये मोह। सम्यक् सम्यक् शिवानी महोदया सम्यक् उत्तरितवती। स्वागतं महोदयायाः वयं कुर्मः। इतोपि इदानीं द्वितीयं गीतम् अनुदितं गीतमहं दर्शयामि भवद्भ्यः। अयि मदीयधरे रमणि मम मम नाडिषु तव प्रेम बहेत् मयि तव रागः न क्षीयेत निःसृत्य शरीरात् रुधिरम् इत्थं भणति इति अहम् अत्र हिण्ट् इति ददामि। इति राष्ट्रभक्तिगीतमस्ति एकं राष्ट्रस्य। अस्तु, इदानीम् अहं वदामि कः अस्य उत्तरं दास्यति। अन्तरिक्षः दातुं शक्नोति वा उत्तरं? न जाने। अस्तु, सानु महोदयः भवान्। अस्तु, इदानीं दीपज्योतिः ददाति। मनोज मुन्तशिरस्य गीतमिदं नाम पङ्क्तयः न स्मर्यन्ते। अस्तु, नाम चलचित्रस्य नाम वदतु कृपया यदि स्मर्यते। अक्षय कुमारस्य चलचित्रं इत्यस्य गीतं खलु? सम्यक् कृपया गीतं गायन्तु। मम नाम गीतं न श्रुतं मया कदापि। केसरी इत्यस्य गीतम् एकवारं श्रुतमासीत्। अहमपि तदेव, परन्तु अधुना पङ्क्ति अन्यः कश्चित् गायति चेत् गायतु। किम्? ओ मेरी जमी वाला गाना अस्ति। तदेव कश्चित् गायतु शक्नोति वा? विपाशा भवती गायतु। ए मेरी ज़मीं महबूब मेरी नस नस में तेरा इश्क बहे फिर प्यार कभी भी कम न हो चाहे जान मेरी ये रहे न रहे। सम्यक्। अत्र अनुमानप्रमुखाः अनुमाने प्रवीणाः दृश्यन्ते। अस्माकं सर्वेपि उत्तरदातारः इदं श्रवणे व्यस्ताः। अस्तु अनुमाने भवन्तः प्रवीणाः सन्ति। अस्तु, इदानीम् अहं गीतान्तरम् अनुदितं गीतान्तरं दर्शयामि। त्वं वायुवत् वहसि अहं सिकतावत् उड्डयामि। किमस्ति? श्रुतं कदाचित् श्रुतं। कः त्वयि एवं स्नीयति यथा अहं त्वयि स्निह्यामि। गोविन्द महोदयः भवान्। तत्तु एतत् गीतं तत्रत्यं वर्तते मन्ये। जीनियस् मूवी अस्ति खलु? न ततः नास्ति। यमहम् आदिशामि स एव वदेत् प्राथम्येन। द्वितीयः पङ्क्ति अहमपि जानामि। गोविन्द महोदय, भवन्तः सविनयं प्रार्थ्यन्ते यत् मध्ये आलापः भवतां बाधकः अस्ति अस्मभ्यम्, अतः तथा आलापं माचरन्तु। यमहम् आदिशामि स एव उत्तरं वदेत्। गोविन्द महोदयः। अस्तु, इदानीं
असमर्थः वा? ओ भवान् सर्वदा शास्त्रे एव रतः दृश्यते, अतः वैपरीत्यम् अस्ति भवतः, तदापि पृच्छामि। अहम् अश्विनी लङ्के महोदयाम् इदानीं पृच्छामि। अभिषेक महोदय, अवश्यं महोदय। यदि उत्तरं न प्राप्नोति तर्हि तत् फेस्बुक् जनानां कृते त्यजतु। ओहो, टिप्पण्यां ते अनन्तरं दास्यन्ति। अन्यं प्रश्नं स्थापयितुं शक्नोति, तत्र ते ऊहित्वा तत्र वयम् उत्तरं दद्मः टिप्पणीरूपेण। अस्तु अस्तु, अत्र अस्य प्रश्नस्य उत्तरम् अश्विनी लङ्के इदानीं ददाति। वदतु महोदय। पवनवर्यः। अहं प्रथमा पङ्क्तिं तु न स्मरामि, द्वितीया पङ्क्ति अस्ति कौन तुझे इतना चाहेगा जितना मैं प्यार करूं। किञ्चित् अनुमितं सम्यक्। साधुवादाः महोदयायै, साधुवादाः करतलध्वनिना। महोदयायाः अनुमानशक्तिमहम् इतः प्रशंसामि। सम्यक् गीतमस्ति। वायु की हवा तरह के जैसे चलता है तू, मैं रेत जैसे उड़ता हूँ। सम्यक् सम्यक्। इदानीं गीतान्तरं वयं गच्छामः। भवन्तः तत्र रागे निमग्नाः मा भवेयुः इति धिया अहं गीतान्तरं गच्छामि। इदानीम् इतोपि एकं राष्ट्रभक्तिगीतम् इदानीम् अनुदितं दर्श्यते भवद्भ्यः। शत्रुमादिश यत् स्वकीय सीम्नि भवनं शिक्ष्यताम्, भारतम् अमरं मदीयं सत्यवचनं शिक्ष्यताम्। अस्य गीतस्य अनुमानाय अहम् अश्विनी शास्त्री ठक्कुरं महोदयम्, अश्विनी शास्त्रिणं निवेदयामि, यतोहि सः विशिष्टः जनः अस्य अनुमानस्य कर्तृत्वेन। महोदय, अश्विनी महोदय। पवनवर्यः, शत्रु को आदेश दे दो कि हमारी सीमा में न भो गीतम् अनुमीयताम्। गीतम् अस्य अनुवादः अस्माभिः न जिज्ञास्यते। पवनवर्यः, तत्र अभिषेकमहोदयस्य चित्रं दृश्यते, तत्र विकल्पः आयाति, भवन्तः सर्वेषां चित्रं द्रष्टुं शक्नुवन्ति। पुनश्च तत्र कामेंट्स् मध्येपि केचन उत्तराणि आगतानि सन्ति। यदि आदिशति चेत् अहं वदामि। हा, वदतु वदतु। अस्य अनुवादस्य अस्य न प्रथमानां मा स्यात् अस्य कश्चित्। अस्तु अस्तु, यदि अस्य कश्चित् वदति चेत् इतोपि कश्चित् इच्छति। दुश्मन को कह दो अपनी हद में रहे। हाँ सम्यक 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 अनुमातुं सम्यक प्रयतते विपाशा। मेरा भारत अमर है, सच बात बता दे। सम्यक सम्यक भवती समीपमेव अस्ति भवती। अहं न जानामि गीतं मणिकर्णिका इत्येकं चलचित्रम् अस्ति, ततः एकं गीतम् अस्ति दुश्मनों अतएव भवान् अतएव उपदिष्टः अत्र अनुमातुम् इदं गीतम्। अग्रे अन्तिम। अस्तु। हे मुझे सौगंध भारत। यन्त्रं बहु तत्र वैपरीत्यं भजते। समयः समाप्तः प्रायः अभिषेक। अस्तु अस्तु, क्रीडान्तरं वयं गच्छामः। विघ्नेशाय धन्यवादः। अस्तु, बहुशः धन्यवादाः विघ्नेशमहोदयाय, यत्तेन इदं महत् मनोरञ्जकम् अस्माकं किञ्चित् कार्यम् अस्मभ्यं तेन विहितं। तस्मै बहुशः धन्यवादाः विघ्नेशाय। अहं क्रीडान्तरम् इदानीं गच्छामि। सा च क्रीडा वर्तते महाकविस्त्वहम् अन्यतमः। अत्र किमस्ति, केषाञ्चित् प्रसिद्धानां संस्कृतमहाकवीनां पङ्क्तयः भवद्भ्यः दर्शयिष्यन्ते। ताः पङ्क्तिः दृष्ट्वा भवद्भिः सः महाकविः अनुमेयः, यत् कोऽसौ महाकविः तदेव शीर्षकं वर्तते, महाकविष्वन्यतमोऽहम् इति। अस्तु, अहमिदानीं प्रारभे क्रीडामिमाम्। समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव, सतत्रन्यवसद्भ्रात्रा सह सत्कार सत्कृतः, रूपसंहननं लक्ष्मीं सौकुमार्यं सुवेशताम्।
मनसापि यदन्येन न शक्यं धरणीतले। अस्य प्रश्नस्य दातारः ये भवितुम् अर्हन्ति तान् अहं साक्षात् न पृच्छामि, यतोहि ते सारल्येन अस्य उत्तरं दास्यन्ति। अतः अहम् अत्र सानु महोदयं पृच्छामि प्राथम्येन। कः अत्र महाकविः यस्य इमाः पङ्क्तयः सन्ति? सानु महोदयः। भवान् विषयं दृष्ट्वा पदविच्छित्तिं दृष्ट्वा अपि अनुमातुं शक्नोति यत् कः कविः अत्र भवितुम् अर्हति। तत्र नैकानि किमिति नैवं नैवं अहं यते किम् अस्तु अस्तु अहं फेसबुक तः टिप्पणीं पठिष्यामि अनन्तरम्। अस्तु अवश्यम् अवश्यम्। अश्विनी महोदय, ठक्कुर महोदय वदतु। अत्र रामायणे पङ्क्तिः भाति, अत्र भारवी इति मन्यामि। ओहो, रामायणे रामायणस्य पङ्क्तिः भाति, भारवी महाकविः कथं विरोधः लक्ष्यते? वाल्मीकिः एव, समुद्र इव गाम्भीर्ये संक्षेप रामायणतः साक्षात् वाल्मीकि रामायणतः एव पद्यमिदं तर्हि अस्तु। भगवतः रामचन्द्रस्य गुणानुवादावसरे इमाः पङ्क्तयः रामायणे। अस्तु सम्यक्। इदानीम् एकां द्वे वा टिप्पणीः तत्र उत्तरत्रयम् आगतं, पुनश्च विघ्नेश महोदयस्य उत्तरं तत्र समीचीनं वर्तते। अस्तु अस्तु विघ्नेश महोदय, साधुवादाः। भवत् काव्यविषयकं ज्ञानम् इदानीम् अस्माभिः लक्ष्यते। धन्यवादः। इदानीं स्नेहात् सभा जयितुमेत्यधि नान्यमूनि नीतोत्सवेन जनकोद्यगतो विदेहान् विश्वम्बरा भगवती भवतीमसूत राजा प्रजापति समो जनकः पिता मे। भवन्तः कवेः पदविच्छित्तिं नाम पदविन्यास शैलीं दृष्ट्वापि अनुमातुं शक्ष्यन्ति, इतोपि विषयं दृष्ट्वा अनुमातुं शक्ष्यन्ति, पात्राणि दृष्ट्वा। अहम् आदिशामि केन असौ प्रश्नः समाधेयः। अन्तरिक्षः प्रश्नमिमं समादधतु, कृपया समादधातु। भवतां मुखकमलं न दृश्यते, अन्तरिक्षः इदानीं दृश्यते। भवान् तत्र पङ्क्तिः पश्यतु। अहम् अतिथीनपि प्रार्थयामि यत् तेपि अत्र यदि उत्तरं कस्याश्चित् पङ्क्तेः महाकविं ते जानन्ति चेत् तेपि मध्ये आगत्य वक्तुं शक्ष्यन्ति। केनचित् उक्तं कालिदासः, पुनः केनचित् उक्तं भवभूतिः। सम्यक् शिवानी महोदय सम्यक् उत्तरितं। भवभूतेः नाटकात् उत्तररामचरितात् इमाः पङ्क्तयः उद्धृताः सन्ति। सम्यक् शिवानी महोदय सम्यक् उत्तरयति। ज्योतिः प्रथमम् उत्तरं दत्तवान्। अस्तु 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 टिप्पण्याम् अस्तु, परन्तु तेन पूर्वं श्रुतम्। अस्तु ते अनन्तरं शृण्वन्ति। अत्र यावन्तः प्रेक्षकाः सन्ति तदन्ये ये सन्ति अतिथयः अपि च आमुखपटले पश्यन्तः प्रेक्षकाः ते अपि पङ्क्तिः दृष्ट्वा उत्तरं दातुं समर्थाः सन्ति, शक्ष्यन्ति। नाम अत्र तेभ्यः अपि अवसरः अस्ति अस्माभिः दीयते। अस्तु, अत्र कोऽयं भो निभृतं तपोवनमिदं ग्रामीकरोत्याज्ञया तस्मात् प्रजापालनमात्र बुद्ध्या हतेषु देहेषु गुणा धरन्ते सोत्साहानां नास्त्यत्य साध्यं नराणां मार्गारब्धा सर्वयत्ना फलन्ति वृद्धस्य विप्रचन्द्रस्य भवान् राहुरिवोत्थितः। अत्र किमस्ति? छन्दसां वैविध्यं मया कल्पितमस्ति। एकस्मिन्नेव छन्दसि सर्वाः पङ्क्तयः न सन्ति। भिन्ने भिन्ने छन्दसि चतस्रः अपि पङ्क्तयः सन्ति। इदानीम् अहं भावेशमहोदयं वदामि उत्तरं दातुं। भावेशमहोदयः कृपया वदतु। कः महाकविः एतासां पङ्क्तीनां कर्ता वर्तते? अभिषेक उपाध्यायः। ओहो, अहं भो कथम् एतत् कवित्वं मयि कदापि न सम्भविष्यति। अस्तु, भावेशमहोदयः
उत्तरयतु कृपया। भवान् न समर्थः वा? अहं जाने। अहम् अस्तु। अहं दीपः प्रयत्नं सर्वज्ञः करोमि। न जानामि। ओहो सम्यक्। माघेन न न न अस्तु दीपज्योति। अन्तिमा पङ्क्तिः मध्यमव्यायोगस्य अतः भासस्य। माघेन अन्तिमा पङ्क्तिः भवभूते सोरि अन्तिमा पङ्क्तिः मध्यमव्यायोगस्य वर्तते इति कृत्वा भासस्य। ओ सम्यक् सम्यक्। अत्र इदमपि अस्ति यत् यदि सर्वाः पङ्क्तयः न भवद्भिः परिचीयन्ते तत्रत्याम् एकाम् अपि पङ्क्तिं भवान् यदि परिचिनोति तया पङ्क्त्या तस्याः महाकविः कः इति ज्ञातुं शक्यते। सम्यक् उत्तरितम्। अन्तिमा पङ्क्ति मध्यमव्यायोगस्य, तृतीया पङ्क्ति प्रतिज्ञा यौगन्धरायणस्य, द्वितीया पङ्क्ति कर्णभारस्य इति नाटकात् वर्तते। स्वप्नवासवदत्तम् इत्यस्मात् नाटकात् प्रथमा पङ्क्तिः वर्तते कोऽयं भो इति। सम्यक् उत्तरितं दीपज्योतिषा। मया अधुना गन्तव्यम् अस्ति, अतः विपाशाम् अहम् अधुना होस्ट् रूपेण नियुज्य अस्तु अस्तु। इदानीं यः पूरयन् कीचकरन्ध्रभागान् निधानगर्भामिव सागराम्बरां न खलु सपदि भोक्तुं नापि शक्नोमि मोक्तुम्। अहं जानामि भावेश महोदयः। क्षणं तिष्ठन्तु कृपया। मम यन्त्रम् इदानीं मरणावस्थायां गच्छति, अतः तस्मै ऊर्जा मया देया अस्ति। क्षम्यताम् क्लेशाय। अस्तु। न खलु सपदि भोक्तुं नापि शक्नोमि हातुं त्यामायतेन विद्वत्सु यः काञ्चनमिवाग्निषु। अत्र कः महाकविः इति अत्र उत्तरं वदिष्यति अश्विनी लङ्के महोदय। न जानामि अहम्। ओहो अस्तु। द्वितीयः अस्तु अन्तरिक्षः वदेत्। कालिदासः। सम्यक् सम्यक् उत्तरितम्। अन्तरिक्षः शास्त्रीय द्वितीयवर्षे कालिदासस्य अभिज्ञानशाकुन्तलम् अपठत्। तत्र इयं पङ्क्तिः राजते, न खलु सपदि भोक्तुं नापि शक्नोमि मोक्तुं। न शक्नोमि प्रथमा पङ्क्ति तावत् रघुवंशस्य द्वितीय सर्गे कुमारसम्भवस्य द्वितीया पङ्क्तिः प्रथमा अहं वदामि। ओ उत्तरदातारः कृपया अहं वदामि। प्रथमा पङ्क्तिः कुमारसम्भवस्य वर्तते, द्वितीया पङ्क्तिः रघुवंशस्य द्वितीयसर्गस्य वर्तते। न क्षम्यतां, तर्हि प्रथमा पङ्क्ति एव द्वितीय रघुवंशस्य प्रथम द्वितीयसर्गस्य शोधस्य विषयः वर्तते। सर्वे शोधच्छात्राः एव सन्ति। गृहं गत्वा कुर्याम, यतः अधुना समयः समाप्तः वर्तते। अस्तु अस्तु। अन्तिमा च पङ्क्ति मालविकाग्निमित्रस्य वर्तते। एकम् इतोपि तत्र प्रायः अवकाशः न वर्तते। अभिषेकः कविद्वयं परिचित्य अथवा एकं महाकविं परिचित्य समाप्तिं यास्यामः। अहं जाने। अस्तु अस्तु। असंस्कृतेषु तत्र पश्यतु, फेस्बुक् मध्येपि दृष्टारः सन्ति, तेपि तत्र कियत् औत्सुक्यम् अस्माकम् अत्र उत्तरदातॄणां वर्तते। ये खलु तेषाम् इयत् पाण्डित्यं वर्तते यत् ते पङ्क्तिः अश्रुत्वैव तासां महाकविः कः इति साक्षात् वदन्ति इति दृष्ट्वा अस्माकं सन्तोषः जायते। सम्यक् उत्तरितम्। अस्तु, अन्तिमं तत्र महाकविं परिचित्य क्रीडामिमां समापयिष्यामः। इदानीमहं भूरिभुजशाकमुच्चितत् भो शृण्वन्तु कृपया सर्वे। मर्जुनवनं व्यधादयम्
तव कृष्ण गुणास्ततो नरैरसमानस्य अस्तु दधत्य गण्यता मुख्यम् उल्लसित त्रिरेखमुच्चैर्विधुरभ्रूयु गभीषणं दधानः समिताविति। अस्तु अत्र पदविच्छित्तिमेव दृष्ट्वा वयम् अनुमातुं शक्नुमः यदत्र कः महाकविः। शृण्वन्तु अहम् उत्तरदातारं चिनोमि। गोविंद पौडेल महोदयः इदानीं एतासां पङ्क्तीनां महाकविः कः इति वदति। गोविंद पौडेल महोदयः। अस्तु इदानीं पञ्चपङ्क्तयः सन्ति खलु? अवश्येन चतस्रः पङ्क्तयः सन्ति। अन्तिमा पङ्क्तिः अन्या एव। न अवश्यं चतस्रः अपि एवं सत्यम् अयं माघस्य। सम्यक् शिशुपालवदात् इमाः पङ्क्तयः उद्धृताः सन्ति। नमो नमः प्रेक्षकाः। इदानीं वयम् अमुं क्रीडा कार्यक्रमं समापयामः। धन्यवादाः सर्वेभ्यः। नमो नमः। धन्यवादाः भवद्भ्यः संस्कृतसम्भाषणशीलेभ्यः सर्वेभ्यः। इतः परं द्वितीयो भागः इदानीम् अस्माभिः आचर्यते। इदानीं समापनक्रमः। अस्माकं सम्मान्याः अतिथयः जयपुरप्रान्तस्य प्रान्तप्रचारकमहोदयाः डॉक्टर शैलेन्द्रमहोदयाः अत्र सन्ति। ते अस्माकं सर्वेषामपि मार्गदर्शनं करिष्यन्ति। तान् अहं सविनयं प्रार्थये कृपया स्वकीय उद्बोधनेन अस्मान् कृतार्थयन्तु इति। डॉक्टर शैलेन्द्र महोदय। नमस्कार। सभी को नमस्कार। संस्कृत भारती के ये 7 दिवसीय जो अपना समारोह चल रहा था, इसका आज समापन समारोह है। संस्कृत भारती ने इसको आयोजित किया, सफलता से ये कार्यक्रम सफल हुआ। ये उसका समापन समारोह है। इस समापन समारोह में उपस्थित अपने क्षेत्र संगठन मंत्री आदरणीय हुल्लास जी सब, क्षेत्र प्रांत और अपने संस्कृत भारती से जुड़े हुए सभी ऐसे कार्यकर्ता बंधु भगिनी, इस समारोह में उपस्थित सभी अन्य बंधु और भगिनी, हम सब लोगों ने आयोजन सफल किया। इसके लिए आप सभी लोगों को बहुत बहुत साधुवाद। वास्तव में अभी जो सांस्कृतिक कार्यक्रम चल रहा था ये काव्यमय, उसके बीच में किसी को भी ऐसा भाषण अच्छा नहीं लगेगा, वो और आगे चलता रहता तो और अच्छा होता। लेकिन समय की अपनी एक मर्यादा है, उस नाते से उसको अब पूर्णता की ओर ले जाने का काम मुझे दिया गया है। ये अपना जो 2019-20 को अगर देखें, ये वर्ष अनेक विषयों के लिए हमें अपने विचारों के नाते से बहुत ही महत्वपूर्ण रहा। अभी पिछले ही दिन 5 अगस्त को ही हम सब ने अपने मर्यादा पुरुषोत्तम भगवान श्री राम का भव्य दिव्य मंदिर बने, उसका भूमि पूजन कार्यक्रम देखा। लोगों ने कहा कि ये केवल अयोध्या में एक भूमि पूजन कार्यक्रम नहीं है, तो वास्तव में पृथ्वी पूजन का कार्यक्रम था। इससे पहले ऐसे ही जम्मू कश्मीर अपने भारत का सिरमौर है, वहाँ के विषय में लोगों को लगता था कि हमेशा समस्या बनी रहेगी, लेकिन धारा 370 इतनी आसानी से हट गई कि लोगों को कल्पना ही नहीं, अकल्पनीय रहा वो भी। कुछ व्यवधान कोरोना नामक महामारी जो आई उसके कारण से आया, लेकिन इस कालखंड का भी हम सब लोगों ने बहुत अच्छे प्रकार से सदुपयोग किया। अनेक अपने कार्यक्रम, बैठकें, इसका आयोजन हुआ। साथ में एकांत में हम लोगों ने अध्ययन भी पर्याप्त किया, अपने चिंतन मनन के लिए भी अवसर मिला। दूसरी ओर समाज में जो ऐसे त्रस्त थे, परेशान थे, महामारी के कारण से निःशब्द थे, ऐसे सब लोगों को भी सेवा कार्य का भी अपने संगठन सब लोगों ने मिल करके
समाज की सेवा भी बहुत बढ़ चढ़ करके। ये पहला अवसर हुआ कि इतनी बड़ी संख्या में सेवा कार्य हुए, क्योंकि ये महामारी भी पूरी विश्वव्यापी थी। सेवा कार्य भी पूरे देश में ही नहीं, जहां जहां ऐसे अपने संगठन के लोग हैं सब जगह अपने द्वारा सेवा कार्य चले। समाज का भी बहुत ज्यादा प्रतिसाद मिला। हम सब संस्कृत से जुड़े हुए हैं, तो बात अगर संस्कृत की करेंगे तो संस्कृत वास्तव में भारतीय संस्कृति से ही जुड़ा हुआ। अगर भारतीय संस्कृति को जानना है तो संस्कृत को भी जानना अनिवार्य है। संस्कृत ने विश्व को अनेक चीजें दी हैं। संस्कृत विश्व की सबसे समृद्ध भाषा है। यह केवल साहित्य, दर्शन या अध्यात्म में ही नहीं, तो हम सब देखते हैं कि ये गणित में भी, विज्ञान में भी, और औषधि, चिकित्सा, विज्ञान शास्त्र, नौका शास्त्र, अपने जितने भी ऋषि मुनि हुए, वास्तव में सब लोग वैज्ञानिक थे। सबने अध्ययन किया, सबने रिसर्च किया और उन्हीं बातों को आगे शास्त्र के रूप में हमारे सामने प्रस्तुत किया है। आज विश्व का जितना भी ज्ञान विज्ञान है वो सब संस्कृत में भरा पड़ा है। और विशेष रूप से भारत का जो ज्ञान विज्ञान हो, चाहे साहित्य हो, चाहे दर्शन हो, चाहे आयुर्वेद हो, वो संस्कृत में ही है। आज इस कारण से पूरे विश्व में जो है एक संस्कृत की प्रतिष्ठा भी हो रही है। और अभी जो कुछ दिन ही पहले नई शिक्षा नीति आई है, उसमें भी संस्कृत के महात्मा को कहीं न कहीं रेखांकित किया गया है। हम सब जानते हैं कि जब थॉमस अल्वा एडिसन ने ग्रामोफोन की खोज की, तो उनको लगा कि किसी प्रसिद्ध व्यक्ति से इसकी रिकॉर्डिंग करनी चाहिए। तो उन्होंने उस समय विद्वान व्यक्ति और संस्कृत के जानकार प्रोफेसर मैक्स मुलर को उन्होंने चुना। उनसे उनकी वार्ता हुई, उनको निश्चित तिथि को बुलाया गया। पूरा सभागार लोगों से भरा पड़ा था। उसमें जैसे ही वो ग्रामोफोन लेकर आए, रिकॉर्डिंग के लिए इनके सामने रखा गया, प्रोफेसर मैक्स मुलर के सामने, तो उन्होंने जो बोला वो वहां किसी को समझ में नहीं आया, क्योंकि वो संस्कृत में था और ऋग्वेद का पहला श्लोक था, अग्निम इले पुरोहितम, ऐसा उन्होंने बोला। तो जब किसी को समझ में नहीं आया तो स्वयं मैक्स मुलर जो है मंच पर आते हैं और उन्होंने कहा कि ये जो भारत का चिंतन है, जो भारत का दर्शन है, जो हम लोग जब कुछ भी नहीं जानते थे, ऐसे ही घूमते थे, तो भारत के लोग उस समय ज्ञान विज्ञान में बहुत आगे थे। और वहाँ जो वेद पुराणों की रचना हुई है, उसमें सबसे पुराना जो ऋग्वेद है, उसका ये श्लोक है। तो पहले जो इनकी रिकॉर्डिंग सुनने के बाद तालियों की गड़गड़ाहट हुई थी, दूसरी बार लोग खड़े हो गए और पूरे सभागार में तालियों की गड़गड़ाहट शुरू हो गई। लेकिन पहली बार तो ग्रामोफोन की जो रिकॉर्डिंग वो बिल्कुल उनकी मैक्स मुलर की आवाज सुनने के कारण से हुई थी। लेकिन दूसरी बार भारत का जो दर्शन है, भारत का जो ज्ञान विज्ञान था, उसके लिए, उसके सम्मान के लिए सब लोग खड़े हो गए और कई मिनट तक तालियों की गड़गड़ाहट चलती रही। तो ऐसा अनेक क्षेत्र हम देखें। अगर विमान शास्त्र की बात करें तो अनेक ऋषि मुनियों ने इस दिशा में काम किया, लेकिन जो सबसे प्रसिद्ध है वो भरद्वाज ऋषि ने कई पुस्तकें लिखी। उसमें एक है यंत्र सर्वस्व। उसके भी 20वें प्रकरण में उन्होंने यंत्र का जो विमान चालक है उसको रहस्यमयी कहा, उसको क्या क्या जानकारियां चाहिए, ये पूरा विस्तार से उन्होंने वर्णन किया है। वो किस प्रकार से विमान को अदृश्य कर सकता है, किस प्रकार से विमान को सर्पाकार गति से चला सकता है, कैसे उसको भोजन करना चाहिए, कब कब करना चाहिए, और कौन सी ऐसी जड़ी बूटी खाए कि वो कई महीनों तक अगर भोजन नहीं भी मिलता तब भी वो रह सके। तो ऐसे अनेक चीजों का उसमें विस्तार से वर्णन है। केवल इतना ही नहीं, नौका शास्त्र में बात करें तो नौका शास्त्र भी अपना बहुत उन्नत था, और ये तो अभी 18वीं शताब्दी तक था। वो चाहे ढाका का मलमल हो,
या मुंबई और जो कोलकाता के विमान नौका बनाने के कारखाने हो, तो वो विश्व में कहीं भी इस स्तर के ऐसे नौकाएं नहीं बनती थी। लेकिन जो पुराने कालखंड में, अभी हम सब लोग महर्षि वाल्मीकि की चर्चा कर रहे थे, तो महर्षि वाल्मीकि द्वारा जो रचित रामायण है उसमें भी अयोध्या कांड में वर्णित युक्त कल्पतरु है, उसमें 10 प्रकार के नौकाओं का वर्णन है। नौकाओं का पूरा नाम है, उनके वो कितने आकार की होनी चाहिए, कितनी लंबाई चौड़ाई ऊंचाई कितनी होनी चाहिए, उसको चलाने वाले कितने लोग होने चाहिए। तो ऐसा विस्तार से वर्णन है। केवल नौका शास्त्र विमान शास्त्र ही नहीं, तो चाहे वो रसायन शास्त्र की बात करें तो पारे से सोना कैसे बनाया सकता है इसका भी वर्णन है। और बहुत बात तक अपने लोग जानते रहे, लेकिन कुछ बातों का दुरुपयोग न है, पीढ़ी दर पीढ़ी जो चीजें आती थी वो शायद आगे नहीं बढ़ पाई। फिर भी ये शोध का विषय है। अगर चिकित्सा क्षेत्र में बात करें तो आयुर्वेद के छात्र आज भी उनको संस्कृत पढ़ना पड़ता है, क्योंकि उनका सारा जो चिकित्सा शास्त्र है वो चाहे सर्जन के रूप में, शल्य चिकित्सा के रूप में, चिकित्सक के रूप में सुश्रुत हो, चाहे वो चरक हो या धन्वंतरी हो, उनके जो शास्त्र लिखे हैं उसको भी आज अध्ययन करना पड़ता है। वो सारा ज्ञान विज्ञान संस्कृत में ही है। तो आज पूरे विश्व में केवल संस्कृत का ही नहीं, तो संस्कृत के कारण से भारतीय संस्कृति की पुनर्प्रतिष्ठा हो रही है। हम 2013 से देखें तो चाहे अमेरिका की सीनेट हो या ब्रिटेन की सीनेट हो, उन दोनों जगह दीपावली मनाई जाती है। अमेरिका में जो वहाँ की सीनेट का शुभारंभ है वो वेद मंत्रों के साथ होता है। तो ऐसे अनेक विषय आज जो भारत के जीवन मूल्य हैं उन सब की स्वीकारता पूरे विश्व में हो रही है, चाहे वो योग हो, आध्यात्म हो, दर्शन हो या आयुर्वेद हो। तो सब जगह धीरे धीरे इन चीजों की मांग बढ़ रही है। इस कारण से जब संयुक्त सुरक्षा पर अपने इसका विषय आया योग का, तो इतने एक साथ 160 से अधिक देशों ने उसका समर्थन किया और बाद में अनेक देशों ने उसको अपने यहाँ स्वीकार करके योग दिवस के रूप में 21 जून पूरे विश्व में मनाया जाने लगा। प्रस्ताव भारत से गया। तो आज हम सब देखते हैं तो पूरे विश्व में भारतीय संस्कृति की फिर से धाक जम रही है। भारत की स्वीकारता और भारत के विचारों की स्वीकारता बढ़ रही है। और इस कोरोना की महामारी के कारण से फिर से भारतीय दर्शन की ओर लोग अग्रसर हो रहे हैं। आज सब कुछ छोड़कर भारत के आध्यात्मिक क्षेत्रों में हिमालय की ओर, चाहे अपने यहाँ अनेक ऐसे जो धार्मिक स्थान है वहाँ सब कुछ अपना धन वैभव छोड़ करके यहाँ भारत के आध्यात्मिक चिंतन के लिए, भारत के दर्शन को जानने के लिए अपना संपूर्ण जीवन लगा दे रहे हैं। अभी कल परसों ही आप लोगों ने पढ़ा होगा कि एक विदेश से आए और यहाँ अपने उज्जैन में गए। उज्जैन में जाकर के वो नर्मदा माता के विषय में सुने, नर्मदा के किनारे गए, वहाँ स्नान किया, वहाँ दर्शन किया, पूजा किया। बाद में एक पहाड़ी पर चले गए, वहाँ उनको एक महात्मा मिले, उनके शिष्य बन करके जीवन अपना पूरा वहीं लगा दिया। तो पुराने समय में भी हम देखते हैं कि भगिनी निवेदिता स्वामी विवेकानंद जी के सानिध्य में आई और बाद में अपना संपूर्ण जीवन भारत में भारतीय संस्कृति और यहाँ शिक्षा के प्रचार प्रसार में लगा दिया। कितना कठिनाई भी उन्होंने सहा। भगिनी निवेदिता के विषय में कहा जाता है कि जब वो शिक्षा के लिए ऐसा विद्यालय खोलना है विशेष रूप से बालिकाओं के लिए, तो कोलकाता के बाजार में जगह जगह ऐसे व्यापारियों से पैसे मांग रही थी। एक जगह व्यापारी ने मना कर दिया, दोबारा फिर मना कर दिया, तीसरी बार भी मना करने पर जो नहीं मानी
तो उसने आगे बढ़ करके उनको थप्पड़ मार दिया, लेकिन वो विनम्रता के साथ यही कहा कि ठीक है, अब थप्पड़ तो मार दिया लेकिन मेरे बच्चों के लिए तो कुछ दे दो। अंत में उसको शर्मसार होना पड़ा और उनको सहयोग किया। तो ऐसे जो भी वहां से आया, यहाँ आकर के अपने दर्शन के कारण से, अपने भारतीय संस्कृति के कारण से यहीं रच बस गए और यहीं के भारतीय संस्कृति के ही उत्थान में वो सब लगातार लगे रहे। तो ऐसे अनेक महानुभाव जिन्होंने आज भारतीय संस्कृति और संस्कृति के प्रचार प्रसार में लगे हुए हैं, उसमें बहुत बड़ा योगदान अपने संस्कृत भारती का भी है। संस्कृत भारती ने पीछे एक पुस्तक भी बनाई जिसमें जो भारत का ऐसा ज्ञान विज्ञान है वो सारा उसमें भरा पड़ा है। लेकिन अपने यहाँ जो पुराने समय से लंबे समय गुलामी के कारण से एक गुलामी की मानसिकता बनी थी, जो 1835 में शिक्षा नीति आई, उस शिक्षा नीति के कारण से ऐसे जो यहाँ काले अंग्रेज तैयार हो गए। जब भारत के जो विज्ञान और तकनीकी के सचिव थे राममूर्ति जी, उनके पास वो पुस्तक लेकर गए तो उसमें पाई का मान देखा, ऐसे बोधायन ऋषि द्वारा जो प्रमेय देखा, उन सबको देख करके उनको आश्चर्य हुआ कि भारत में भी ऐसा हो सकता है क्या। तो अपने लोगों ने जब उनको बताने का प्रयास किया तब भी उनको विश्वास नहीं हुआ। उन्होंने केवल यही कहा कि ये तो आश्चर्य करने की बात है, उससे उनको गर्व नहीं हुआ। लेकिन आज अनेक लोग उसको स्वीकार कर रहे हैं, अनेक ऐसे अपने विषय उनकी फिर से स्थापना हो रही है। हम सब लोग ऐसे गौरवमय क्षण के प्रत्यक्ष साक्षी बनेंगे और अपने ही जीवन काल में फिर से भारत माता विश्व के सिंहासन पर आरूढ़ होंगी और भारत का जो भारतीय संस्कृति और भारत का जो ज्ञान विज्ञान है, फिर से भारत विश्व गुरु बनेगा और उसमें हम सब जैसे लोगों का योगदान होगा। आवश्यकता है अपनी गति और ज्यादा बढ़ाने की, केवल कार्यक्रमों तक सीमित न रहे। वास्तव में जब संगठन खड़ा होता है, संगठन के आधार पर ही शक्ति खड़ी होती है और किसी विचार की तभी स्वीकारता होती है जब उसके पीछे शक्ति हो। तो हम सब अनेक ऐसे जो विद्वज्जन इससे जुड़े हैं, अनेक ऐसे जो युवा भी जुड़े हैं, वो सब बंधु भगनी इस दिशा में और अधिक प्रयास करेंगे, स्वयं अपने संस्कृत के ज्ञान पर गर्व करेंगे और अपने जैसे लोगों को समझाएंगे। अभी मैं संस्कृत भारती का विज्ञापन देख रहा था, तो वो जो जितना सुंदर वो चलचित्र बना है, उसको देख करके कोई भी कितना भी आधुनिक अपने को समझता होगा अवश्य प्रभावित होगा। तो ऐसी चीजों को और लाने की आवश्यकता है। हम अधिक अध्ययन करें, अधिक शोध करने की आवश्यकता है। जो भी अपने यहाँ पुराना ज्ञान विज्ञान है वो कैसे जन सामान्य तक पहुंच सकता है, क्योंकि आज हम देखते हैं अगर कहीं न कहीं आयुर्वेद की फिर से प्रतिष्ठा हुई है या योग की भी, तो उसमें बाबा रामदेव जी ने उसको जन सामान्य का विषय बनाया। साधारण भी व्यक्ति योग को जानने लगा कि हम टीवी के सामने बैठकर कुछ न कुछ योगी क्रियाएं कर सकते हैं। ठीक है, उसकी गहराई में जानना होगा तो किसी अच्छे जो योग गुरु हैं उनके ही सानिध्य में करना चाहिए। ऐसे ही संस्कृत भारती ने संस्कृत बोलना भी बहुत सरल तरीके से सिखाया। अनेक लोग उस दिशा में आगे बढ़ रहे हैं, हम सब लोग भी उसके संवाहक बने। इस अवसर पर इतना ही निवेदन करके अपनी बात पूर्ण करता हूँ। पुनः आप सब लोगों को बहुत बहुत शुभकामना, बहुत बहुत बधाई। इस सफल आयोजन के लिए साधुवाद, हार्दिक शुभकामनाएं। आगे भी भविष्य में ऐसे ही सुंदर कार्यक्रम करते रहें और अधिक से अधिक लोग अपने साथ जुड़ें, इतना ही निवेदन करके अपनी बात पूर्ण करता हूँ। धन्यवादाः। इदानीं प्रणाम। भवताम् उद्बोधनेन अस्माभिः काचित् दिशा लब्धा। वस्तुतः इतः 5 वर्षेभ्यः पूर्वं न कश्चित् चिन्तयति स्म यदेवं राममन्दिरस्य वयं दर्शनं कर्तुं शक्ष्यामः।
अद्य तत् स्वप्नम् अस्माकं पूरितम्। एवमेव केभ्यश्चित् वर्षेभ्यः पूर्वं कश्मीरेषु एतादृशी समस्या समाप्ता भविष्यति इत्यपि केऽपि न चिन्तयति स्म। तथैव इदानीं जनाः न चिन्तयन्ति यत् कदाचित् भारतस्य जनभाषा पुनः संस्कृतं भविष्यति। वयम् अस्माकं प्रयत्नः अस्ति, अस्माकं स्वप्नः अस्ति, यस्मिन् दिवसे संस्कृतभाषा विलसेत् जगति समग्रे भव्यं तन्महदद्भुत दृश्यं काङ्क्षे वीक्षितुमाशु। तादृशं दृश्यं द्रष्टुं कार्यकर्तारः प्रयतन्ते। बहु बहु धन्यवादाः अस्माकं प्रचारकश्रेष्ठेभ्यः डॉक्टर शैलेन्द्र महोदयेभ्यः। इदानीम् अहम् अविलम्बमेव अस्माकं पश्चिमोत्तर क्षेत्र संगठन मंत्री श्री हुलास चंद्र महोदय अत्र अस्ति। सर्वेभ्यः कार्यकर्तृभ्यः आथेय वचनं दातुं तं निवेदयामि। नमो नमः सर्वेभ्यः। शैलेन्द्र महोदयेन संस्कृतस्य वैशिष्ट्यं तस्मिन् विषये सम्यक् रीत्या उक्तमस्ति। अस्माकं संस्कृतभारती जयपुर प्रांत संगठनेन संस्कृत सप्ताह कार्यक्रमः आयोजितः। सप्ताहे बहुविध प्रकारकः कार्यक्रमाः अभवन्। भवन्तः सर्वेपि भागं गृहीत्वा उत्साहं प्रदर्शितवन्तः। किञ्चित् चिन्तनं कर्तुं संस्कृत सप्ताह किमर्थम् आयोजितम् अस्ति तस्य विषये किञ्चित् चिन्तनं करणीयम्। वस्तुतः संस्कृत दिनं भवति श्रावणी पूर्णिमा रक्षाबंधन दिने। अस्माकम् इतिहासम् अस्ति, तस्मिन् दिने विद्याध्ययनस्य आरम्भः भवति, उपनयन संस्कारः भवति, एषा परंपरा अस्ति। किन्तु कालक्रमेण सा परंपरा विलुप्ता जाता। अतः यदा संस्कृत भारती संगठन रूपेण आरब्धा तदा एवं चिंतनं कृतं, सर्वे वदन्ति संस्कृतं केवलं साहित्यिकी भाषा, संस्कृतेन कोऽपि न वदति, अतः मृतभाषा। अतः संस्कृत भारती द्वारा संभाषण आंदोलनम् आरब्धम्। अतः ये जना पूर्वं तो सर्वेपि गुरुकुले एव पठन्ति स्म। इदानीं तो गुरुकुलानि बहु न्यूनानि। समाजे केचन अपवादभूता एव गुरुकुले पठन्ति, अन्ये तु सर्वेपि सर्वकारीय विद्यालयेषु प्रैवेट विद्यालयेषु यत्र पठन्ति तत्र विद्यारम्भस्य समयः तु जुलै मासे अस्ति वा अप्रैल मासे एड्मिशन् भवति। अतः संस्कृतभारत्याः कार्यं पठनं पाठनम् अस्ति। अतः न्यूनातिन्यूनं ये संस्कृतं न पठन्ति ते संस्कृत दिनस्य उपरि संस्कृतस्य आरम्भं श्रवणकौशलेन कुर्युः, श्रवणं कुर्युः, अनन्तरं पठनं कुर्युः। तदर्थं वयं संस्कृत दिनं, तस्मिन् दिने संस्कृत संबंध कार्यक्रमः, किन्तु एकस्मिन् दिने कुर्मः चेत् न पर्याप्तम्। अतः तस्मिन् समये 7 दिनानि यावत् कार्यक्रमान् कुर्मः। अतः अत्र मूल विषय अस्ति, तदस्ति ये संस्कृतं न पठन्ति तान् संस्कृतं प्रति आकृष्टुम् एषः संस्कृत सप्ताह अस्ति। अतः अस्माकं कार्यक्रमाः अपि तादृशाः भवन्ति। प्रतियोगिता नाम्ना छात्रैः सह विद्यालयेषु वयं सम्पर्कं कृत्वा विभिन्न प्रतियोगिता, श्लोक प्रतियोगिता, गीत प्रतियोगिता, भाषण प्रतियोगिता, लेखन प्रतियोगिता इत्यादि इत्यादि कृत्वा विभिन्न व्याजेन छात्रान् योजयित्वा न्यूनातिन्यूनं ते अत्र संस्कृत श्रवण संस्कारः, संस्कृत पठन संस्कारः तेषां भवेत्। एतद् उद्देश्य संस्कृत दिनं संस्कृत सप्ताह कार्यक्रमः आयोजितः। किन्तु संस्कृत भारत्याः कार्ये तु 81तमे वर्षे आरब्धः। एतावत्सु वर्षेषु संस्कृत भारत्याः कार्यकारणात् पुनः किञ्चित् कार्यं कुर्वन् समाजेपि अनुकूलता निर्मिता, सर्वकारेपि अनुकूलता आगता। तेन संस्कृतस्य पठनं पाठनं बहुविध प्रकारेण आरब्धम्। अतः चिन्तितं केवलं नूतनानां कृते न, ये पठन्ति तेषां कृतेपि। अतः संस्कृत विदुषां गोष्ठी, विचार गोष्ठी इत्यादि इत्यादि भिन्न भिन्न प्रकारेण तदपि आरब्धम्। एवं संस्कृत सप्ताह अंतर्गते संस्कृतस्य प्रचार कार्यम् एकं, पुनः संस्कृतस्य संगठनस्य सुदृढीकरणं,
यथा इदानीं शैलेन्द्रमहोदयेन उक्तं यावत् पृष्ठे शक्तिः न भवति तावत् साफल्यं न मिलति। संस्कृतेन सह अपि एतादृशी एव स्थितिः आगता। संस्कृतेन सह वस्तुतः शासकाः छलं कृतवन्तः। यथा राममन्दिरस्य इदानीं महोदयेन किञ्चित् बिन्दु उक्तम् आसीत्, राममन्दिरस्य अपि तथा ते प्रयत्नं कृतवन्तः, निर्माणं कथमपि न भवेत्, अतः बाधा स्थापितुं बहुविध प्रयत्नाः आसन्। अतः संस्कृतस्य अपि सा एव स्थितिः। आङ्ग्लीयाः ज्ञातवन्तः अस्माकं संस्कृतितः पूर्वं कापि संस्कृतिः आसीत् इति यदि वदामः चेत् यथा वयं वदामः तथा जनाः कथं करिष्यन्ति। तेषाम् इच्छा आसीत् वयमेव स्मः श्रेष्ठाः, वयं यथा वदामः तथा सर्वे कुर्युः। तदर्थं ते सर्वविध व्यवस्थां कृतवन्तः। भवन्तः इदानीम् अध्ययन व्यवस्थां किञ्चित् पश्यन्तु, भवन्तः इतिहासं पश्यन्ति, तत्र लिखन्ति ईशा पूर्वम् एतावन्ति वर्षाणि इत्युक्ते ते एवं प्रयत्नं कृतवन्तः ईशातः पूर्वं किमपि न आसीत्, किमपि आपतितम् इदानीं स्वीकरणीयम् एव अस्ति, तदा ते वदन्ति ईशातः एतावन्ति वर्षाणि पूर्वं, तथापि ईशां न त्यजन्ति। इत्युक्ते माइलस्टोन् ईशा स्थापितवन्तः, कारणं तेषां शासनम् आसीत्। संस्कृतं तेषां कार्ये मार्गे महती बाधारूपेण आसीत्। यतोहि संस्कृतस्य ग्रन्थः तु बहु पुरातनः, तत्र सर्वविध व्यवस्था आसीत् एव। तर्हि एतस्य विषये कथं निवारणीयम्? अतः ते भ्रम तत्र स्थापितवन्तः। वेदाः तु तत् चरवाहानां गीतानि, गडरियों के गीत इति उक्तवन्तः। न तत्र संस्कृतं तु केवलं साहित्यग्रन्थेषु एव अस्ति, संस्कृतं तु कदापि भाषारूपेण न आसीत्, तत्तु लेखनव्यवस्था एव आसीत् इत्यादि इत्यादि किमपि किमपि उक्त्वा संस्कृतस्य स्वीकारं न भवेत् तथा ते प्रयत्नानि कृतवन्तः। आङ्ग्लीयानाम् आगमनात् पूर्वं भारते शिक्षणव्यवस्था आसीत्, गुरुकुलानि आसन्, विश्वप्रसिद्ध विश्वविद्यालयाः आसन्, तान् सर्वान् नाशितवन्तः, नूतनां व्यवस्थां ते आरब्धवन्तः। तेषां प्रथमा ग्रेजुएट् ये आसीत् तस्य ते कोल्कत्तायां गजारोहणं कृत्वा शोभायात्रां कृतवन्तः। इत्युक्ते एषः प्रथमः पढ्ढा व्यक्ति ग्रेजुएट् इति ते घोषितवन्तः। अस्माकं शिक्षा व्यवस्थां ते अमान्यम् इति कृतवन्तः। अस्माकं डिग्री स्वीकृत्य आगमिष्यति, तस्य कृते एव वृत्ति उद्योगः भवति, तस्यैव सम्माननं भवति, तस्यैव उपाधयः भवति इत्यादि सर्वं कृत्वा संस्कृतं दूरं स्थापितवन्तः। पुनः भारतस्य शासनं स्वतन्त्रं जातं, तथापि अत्र ये आगतः, वस्तुतः यदा भवन्तः इतिहासं पठन्ति, यदा संविधानसभायाः निर्माणं जायमानम् आसीत् तदा एकैकस्य विषयस्य उपसमितयः अपि आसन्। यथा ध्वजस्य कृते राष्ट्रीय पक्षी पशु इत्यादि इत्यादि एवं निश्चयं कर्तुं तदर्थं राष्ट्रस्य भाषा का भवेत् तदर्थम् एका उपसमितिः आसीत्। तत्र सर्वमतम् आसीत्। डॉक्टर भीमराव अम्बेडकरेण अपि एतत् मतं स्थापितम् आसीत्, संस्कृतमेव राष्ट्रस्य भाषा भवेत्। किन्तु शासकाः ये आसन्, ये प्रभावे आसन्, ते अन्ते संस्कृतं भविष्यति चेत् पुनः समस्या भविष्यति, अस्माकं प्रभावः कथं भविष्यति। अतः ते संस्कृतं न भवेत्, तदर्थम् अन्य किमपि भवेत्। अन्य आङ्ग्लं साक्षात् आनयामः चेत् विरोधः भविष्यति। अतः नाम्ना हिन्दीं स्थापितवन्तः, वस्तुतः हिन्दीमपि ते व्यवहारे न आनीतवन्तः। व्यवहारे तेषाम् आङ्ग्लमेव आसीत्, केवलं विरोधः न भवेत् तदर्थं ते हिन्दी नाम इति स्थापितवन्तः, संस्कृतं दूरं कृतवन्तः। संस्कृतस्य कृते केवलं माल्यार्पणार्थम् एकं संस्कृतदिनं घोषितवन्तः, कानिचन पुरस्काराणि घोषितवन्तः, कानिचन उपाधयः पदानि घोषितवन्तः। तेन ये संस्कृतज्ञाः सन्ति ते तुष्टाः भवेयुः। अन्ये सर्वत्र वातावरणम् एतादृशं निर्मितवन्तः, इदानीम् आङ्ग्लं विना तु किमपि न भविष्यति, आङ्ग्लमेव पठनीयम्। पुनः सर्वत्र उद्योगः आरब्धः, शिक्षा व्यवस्थायामपि उद्योगः आगतः। पूर्वं तु निःशुल्कं शिक्षा भवति स्म, यदा उद्योगः आगतः तदा एते उद्योगिनः अपि चिन्तितवन्तः संस्कृतं पाठनेन किमपि न मिलिष्यति, तत्तु निःशुल्कम् अस्ति। अतः ते प्रैवेट् विद्यालयजनाः आङ्ग्लस्य अत्र सर्वं प्रभावं जनितवन्तः, आङ्ग्लमेव भवेत् इति कृत्वा ते आङ्ग्लस्य सर्वम् आङ्ग्लमाध्यमं विद्यालयः, आङ्ग्लमाध्यमं सर्वं भवेत् इति कृत्वा एतद् वातावरणम् एतादृशं कृतवन्तः, संस्कृतं दूरं गतम्। पुनः यदि आनेतव्यम् अस्ति संस्कृतं, तर्हि अस्माकं मनीषिणः चिन्तितवन्तः यावत् पर्यन्तं संस्कृतस्य पृष्ठे बलं न भविष्यति, बलमपि समर्पितं बलं,
स्वार्थिकं बलं न। यथा इदानीम् आङ्ग्लस्य प्रतिष्ठा दृश्यते किन्तु तत्र स्वार्थिक बलम् अस्ति। अतः यदा स्वार्थं समाप्तं तदा ते सर्वे पलायनं करिष्यन्ति, एकापि न तिष्ठति। किन्तु संस्कृतस्य पृष्ठे यत् बलम् अस्ति तद् वस्तुतः समर्पितं बलम् अस्ति। तत्र लाभहानि इति न पश्यन्ति। संस्कृतस्य महात्म्यं दृष्ट्वा संस्कृतस्य प्रति जनाः आगच्छन्ति। पुनः संस्कृते तादृशी शक्तिः अपि वर्तते यत् केवलम् इहलोके न परलोके अपि मार्गदर्शनं कर्तुं शक्नोति, तादृशं संस्कृतम् अस्ति। पुनः युगयुगान्तरं चलति। अतः संस्कृतस्य कृते अस्माभिः बलस्य निर्माणं करणीयम् अस्ति। वयं जानीमः संगे शक्ति कलयुगे, कलियुगे संगठने एव शक्ति भवति। अतः संस्कृत भारती नामकम् एकं संगठनं रचितम् अस्ति। संस्कृतं पठनं पाठनं संस्कृतं सरलम् इति भावः भवेत्, सर्वे संस्कृतं पठेयुः, संस्कृतस्य प्रति एका शक्तिः भवेत्। तदर्थं मेलनानि, उपवेशनानि, सम्मेलनानि, साप्ताहिक मेलनानि, प्रतिदिनस्य पाठनम् इत्यादि इत्यादि कृत्वा एकस्य संगठनस्य निर्माणं जायमानम् अस्ति। भवन्तः युवानः सन्ति, युवानः एव समाजस्य परिवर्तनं कर्तुं शक्नुवन्ति। अद्य युवानः अधिकाः सन्ति इति पवन महोदयेन उक्तम् आसीत्। अतः युवानः एव परिवर्तनस्य पुरोधा भवन्ति। भवतां कृते आह्वानम् अस्ति, अध्ययनम् अध्यापनम् इत्यादि तु जीवने जीवनयापनार्थम् इत्यादि उद्योगः वृत्तिः सर्वं भवति एव, किन्तु तेन सह जीवनस्य एकं लक्ष्यं स्वीकृत्य मम जीवने संस्कृतकार्यं सर्वदा भवेत् इति लक्ष्यं निर्धारणं कृत्वा वयं जीवनस्य रचनाम् एतादृशं कुर्मः। सर्वदा संस्कृतकार्यं कुर्वता भवामः। पुनः वैयक्तिकरूपेण न, संगठनेन सह भूत्वा करणीयं। केवलम् इदानीं मम नाम भवेत्, मम प्रसिद्धिः भवेत्, तदर्थं अहं पृथक् किमपि चालयामि, पृष्ठे चलामि, तदा मम मुख्यदर्शनं न भवति, मम नाम न भवति, मम प्रतिष्ठा न भवति। एतत्तु नाशस्य कारणानि। संगठनस्य कार्यकर्तृभूतं चलामः तदा मम नाम भविष्यति वा न भविष्यति, मम चिन्तितं कार्यं निश्चयेन भवेत् इति मत्वा तद् नीवपुष्पम् इति भूत्वा, नीवप्रस्तरम् इति भूत्वा तेन मानसिकतया यदा कार्यं कुर्मः तदा अस्माकं संगठनबलं भविष्यति। संगठनबलेन संस्कृतस्य रक्षणं भविष्यति। वयम् अग्रे भारतस्य चित्रं यादृशम् इच्छामः तादृशं निर्मातुं समर्थाः भविष्यामः। एतावत् निवेदनं कृत्वा विरमामि। वदतु संस्कृतं, जयतु भारतम्। धन्यवादाः। इदानीं कालः प्रायः अतिक्रान्तः। भवताम् उद्बोधनेन वयं सर्वेपि तुष्टाः, प्रेरिताश्च। इतः परं वयं सभायाः विसर्जनात् प्राक् शान्तिमन्त्रं पठामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। सर्वेभ्यः धन्यवादाः। एकतन्त्रेण विशेषतः मुख्यातिथिरूपेण आगतवद्भ्यः डॉक्टर शैलेन्द्र महोदयेभ्यः, अस्माकं पश्चिमोत्तर क्षेत्र संगठन मंत्रिणे श्री हुलास चंद्र महोदयाय च, अन्येभ्यः प्रेक्षकेभ्यः, विशेषतः क्रीडां ये प्रस्तुतवन्तः तेभ्यः सर्वेभ्यः धन्यवादाः। नमो नमः। नमो नमः महोदय। नमो नमः, प्रणामः।